नमस्ते गणपतये। त्वमेव प्रत्यक्षम् तत्त्वमसि। त्वमेव केवलम् कर्तासि। त्वमेव केवलम् धर्तासि। त्वमेव केवलम् हर्तासि। त्वमेव सर्वम् खल्विदम् ब्रह्मासि। त्वम् साक्षादात्मासि नित्यम्। ऋतम् वच्मि, सत्यम् वच्मि। अवत्वम् माम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानूचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्। नमस्ते गणपतये। त्वमेव प्रत्यक्षम् तत्त्वमसि। त्वमेव केवलम् कर्तासि। त्वमेव केवलम् धर्तासि। त्वमेव केवलम् हर्तासि। त्वमेव सर्वम् खल्विदम् ब्रह्मासि। त्वम् साक्षादात्मासि नित्यम्। ऋतम् वच्मि, सत्यम् वच्मि। अवत्वम् माम्, अववक्तारम्, अवश्रोतारम्, अवदातारम्, अवधातारम्, अवानूचानमवशिष्यम्, अवपश्चात्तात्, अवपुरस्तात्, अवोत्तरात्तात्।